भद्रमक्रन् सेदन्तु गोष्ठेरनजं भस्मे प्रजापतेः पुररूपा इह स्युः इन्द्राय पूर्वे ऋषसो दुहानाः इन्द्रो यज्वने प्रणते च शिक्षते उपेत्तदाति न स्वं वशायते भूयो भूयो रजमितस्य वर्धयन् अभिन्ने खिल्लेन दधाति देवयो नता नशन्ति न दभाति तस्करः मैना अमित्रों व्यतिराधधर्षते देवागुष्टजाभिर्यजते ददाति च ज्योगित्ताभिः सजते गोपतिः सह नता अर्वा रेणुककाटो अश्नुते न सग्गस्कृतत्रमुपयन्ति ता अभे उरुगायमभयं तस्य ता अनो गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छादो गावः सोमस्य प्रथमस्य भक्षः यमाया गावः सजना स इन्द्रः इच्छामे द्रुधा मनसा चिदिन्द्रौ यूयं गावो मेधयथा कृशञ्चतो अश्लेलं चत्कृणुधा सुप्रतीकं भद्रं गृहं कृणुत भद्रवाचः बृहद्वो वयमुच्यते सभासो प्रजापते सूयवसगो रुशन्ते शुद्धा अपस्सु प्रपाणे पिबन्ते मा वस्ते न येषतमाघशकुंसः परिमोहेते रुद्रस्य वृञ्जातो उपेतमुपपर्चनो आशुघोषोपपृच्छ्यताम् उपर्षभस्य रेतसे उपेन्द्रतपवीर्ये ॐ शान्तिः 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 हरिः ॐ।